श्रीदक्षिणामूर्ति अष्टोत्तरशतनामावय ॐ विद्यारूपिणे नमः ॐ महायोगिने नमः ॐ शुद्धज्ञानिने नमः ॐ पिनाकधृते नमः ॐ रत्नालङ्कृतसर्वाङ्गिने नमः ॐ रत्नमौले नमः ॐ जटाधराय नमः ॐ गङ्गाधराय नमः ॐ अचलवासिने नमः ॐ महाज्ञानिने नमः ॐ समाधिकृते नमः ॐ अप्रमेयाय नमः ओं यौरल तारकाय नम ओं भक्तवत्सलाय नम ब्रह्मणे न ओं जगद्व्या ओम विष्णुमूर्तिए नहा ओं पुरातनाय नहा उक्षवाहाय नम ओं चर्मवाससे वासे नहां पीतांबर विभूषणाय नम ओं मोक्षलाय न ओं मोक्षल्ये नहा ओं अंधकार नहा ओं जगत्प ओम विद्याधारिणे न ओं शुक्लपन नम ओं विद्यादाय ने नहां गणाधिपाय नम ओं प्रौढ़ापस्मृति संहर्द नम ओं शशिमौल ओं महास्वनाये नम ओं साम प्रियाय नम ओं अव्यय नहा ओं साधवे नम ओं सर्वेदृताय नम ओं हस्ते वहराय नम ओं श्रीमते मृगधारिणे नहा ॐ वशङ्कराय नमः ॐ यज्ञनादाय नमः ॐ कृतिध्वंसिने नमः ॐ यज्ञभोक्त्रे नमः ॐ यमान्तकाय नमः ॐ भक्तानुग्रहमूर्ते नमः ॐ भक्तसेव्याय नमः ॐ वृषध्वजाय नमः ॐ भस्मोद्दूलितसर्वाङ्गाय नमः ॐ अक्षमालाधराय नमः ॐ महते नमः ॐ त्रिमूर्ते नमः ॐ परब्रह्मणे नमः ओम नागराजताय नम ओं शांत महाज्ञान ओं सर्वोक विभूषणाय नम ओं अर्धनाय नम ओं देवाय नम ओं मुनिदेव्या्याय नम ओं सुरोत्तमाय नम ओं व्याख्यान देवाय नम ओं भगवते नम ओं रविचंद्राग्नलोचनाय नम ओं जगद्गु नम ओं महादेवाय नहा ओं महानंदपरायणाय नम ॐ जटाधारिणे नमः ॐ महायोगिने नमः ॐ ज्ञानमादयङ्कृताय नमः ॐ व्योमकामगङ्गाजलस्ताय नमः ॐ विशुद्धाय नमः ॐ यजये नमः ॐ ॐ ऊर्जिताय नमः ॐ तत्त्वमूर्तये नमः ॐ महायोगिने नमः ॐ महासारस्वतप्रदाय नमः ॐ व्योममूर्तये नमः ॐ भक्तानामिष्टाय नमः ॐ कामफलप्रदाय नमः ओं परमूर्त नम ओं चित्स्वूपिणे नम ओं तेजोमूर्त नम ओं अनामयाय नम ओं वेद वेदांग तत्व नम ओं चतुष्टिकलाने नम ओं भवयोग भयध्वंसी नम ओं भक्ताम नीलग्रीवाय नम ओं ललाटाक्षाय नम ओं गजचर्मणे नम ओं गतिप्रदाय नम ॐ आरागिणे नमः ॐ कामलाय नमः ॐ तपस्विने नमः ॐ विष्णुवल्लभाय नमः ॐ ब्रह्मचारिणे नमः ॐ नमः ॐ गृहस्थाश्रमकारणाय नमः ॐ दान्ताय नमः ॐ श्रमोतां श्रेष्ठाय नमः ॐ सत्यरूपाय नमः ॐ दयापराय नमः ॐ योगिपट्टाभिरामाय नमः ॐ वीणाधारिणे नमः ॐ विचेतनाय नमः ॐ मतिप्रज्ञासुधाधारिणे नमः ॐ मुद्रापुस्तकधारणाय नमः ॐ वेतालादिपिशाचौमुद्राक्षससौमविनाशनाय नमः ॐगाणां विनिहन्त्रये नमः ॐ सुरेश्वराय नमः इति श्रीदक्षिणामूर्ति अस्तोत्रशतरामावली दक्षिणामूर्तिस्तोत्रं गुरुब्रह्म गुरुर्विष्णु गुरुर्देवो महेश्वरः परब्रह्म तस्मै श्रीगुरुवे नमः ॐ यो ब्रह्मणाम् विददाति पूर्वं यो वैवेदांश्च प्रहिणोति तस्मै तं ह देवमात्मबुद्धिप्रकाशं बुभुक्षुर्वैः शरणमहं प्रपज्ये